विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम्
अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः
विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहे रूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम्
अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः
विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः। विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं
सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमयि साख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं
भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्तियुक्तं भजामः विदेहेरूपं भवबन्धहारं सदा सावनिष्ठं सर्वसुखप्रदं तम् अमैसाख्येन च लक्ष्येमीशं गजाननं भक्ति